अनन्तसंसारसमुद्रधारा नौगागिदाभ्यां गुरुभक्तिदाभ्यां वैराग्यसाम्राजदभूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां कवित्रवाराशिनिशागराभ्यां दौभाग्यदावाम्बुधमालिकाभ्यां दूरीकृतानम्रविभक्तदिव्यां नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नतायियो श्रीपतितां समीयो कदचिदप्यस्तु दरिद्रवर्यः मूका च वाच पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नालीकनिकाशपदकृताभ्यां नानाविमोहादिनिविग्रहाभ्यां नमः जनभीस्ततिताभ्यदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नृपालिमौलिव्रजरत्नकान्तिः सरिद्विव्रजशगन्यकाभ्यां निर्वद्वदपां नतलोकपन्देः नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां पापान्तकारापरम्पराभ्यां तापीर्थयेन्द्रकहेश्वराभ्यां दद्याब्धिसंशोषणवाडलाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां श्यामादिसत्कप्रदवैभवाभ्यां सामादिदानव्रदीक्षदाभ्यां रामादनवार्श्रितभक्तिदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्वाचप्रणामहिलेतदाभ्यां स्वाहा ससाक्षद्वरदाभिदाभ्यां स्वादिच्छाद्भावप्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कामादिसर्वव्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां मृतमोक्षदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्।